अथातो मात्राशितीयमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। मात्राशी सर्वकालं स्यात् मात्राशी सर्वकालं स्यात् मात्रा ह्यग्नेः प्रवर्तिका मात्रा ह्यग्नेः प्रवर्तिका मात्रां द्रव्याण्यपेक्षन्ते मात्रां द्रव्याण्यपेक्षन्ते गुरूण्यपि लघून्यपि गुरूण्यपि लघून्यपि मात्राशी सर्वकालं स्यान्मात्रा ह्यग्नेः प्रवर्तिका मात्राशी सर्वकालं स्यान्मात्रा ह्यग्नेः प्रवर्तिका मात्रां द्रव्याण्यपेक्षन्ते गुरूण्यपि लघून्यपि मात्रां द्रव्याण्यपेक्षन्ते गुरूण्यपि लघून्यपि मात्राशी सर्वकालं स्यान्मात्रा ह्यग्नेः प्रवर्तिका मात्रां द्रव्याण्यपेक्षन्ते गुरूण्यपि लघून्यपि मात्राशी सर्वकालं स्यान्मात्रा ह्यग्नेः प्रवर्तिका मात्रां द्रव्याण्यपेक्षन्ते गुरूण्यपि लघून्यपि गुरूणामर्धसौहित्यं लघूनां नातितृप्तता लघूनां नातितृप्तता मात्रा प्रमाणं निर्दिष्टं सुखं यावद्विजीर्यति गुरूणामर्धसौहित्यं लघूनां नातितृप्तता गुरूणामर्धसौहित्यं लघूनां नातितृप्तता मात्रा प्रमाणं निर्दिष्टं सुखं यावद्विजीर्यति मात्रा प्रमाणं निर्दिष्टं सुखं यावद्विजीर्यति गुरूणामर्धसौहित्यं लघूनां नातितृप्तता मात्रा प्रमाणं निर्दिष्टं सुखं यावद्विजीर्यति गुरूणामर्धसौहित्यं लघूनां नातितृप्तता मात्रा प्रमाणं निर्दिष्टं सुखं यावद्विजीर्यति भोजनं हीनमात्रं तु न बलोपचयौजसे सर्वेषां वातरोगाणां हेतुतां च प्रपद्यते भोजनं हीनमात्रं तु न बलोपचयौजसे भोजनं हीनमात्रं तु न बलोपचयौजसे सर्वेषां वातरोगाणां हेतुतां च प्रपद्यते सर्वेषां वातरोगाणां हेतुतां च प्रपद्यते भोजनं हीनमात्रं तु न बलोपचयौजसे सर्वेषां वातरोगाणां हेतुतां च प्रपद्यते भोजनं हीनमात्रं तु न बलोपचयौजसे सर्वेषां वातरोगाणां हेतुतां च प्रपद्यते अतिमात्रं पुनः सर्वान् आशुदोषान् प्रकोपयेत् अतिमात्रं पुनः सर्वान् आशुदोषान् प्रकोपयेत् अतिमात्रं पुनः सर्वान् आशुदोषान् प्रकोपयेत् पीड्यमाना हि वाताद्याः युगपत्तेन कोपिताः आमेनान्नेन दुष्टेन तदेवाविश्य कुर्वते पीड्यमाना हि वाताद्या युगपत्तेन कोपिताः आमेनान्नेन दुष्टेन तदेवाविश्य कुर्वते पीड्यमाना हि वाताद्या युगपत्तेन कोपिताः आमेनान्नेन दुष्टेन तदेवाविश्य कुर्वते पीड्यमाना हि वाताद्या युगपत्तेन कोपिताः आमेनान्नेन दुष्टेन तदेवाविश्य कुर्वते विष्टं भयन्तो लसकं चावयन्तो विसूचिकाम् अधरोत्तरमार्गाभ्यां
सहसैवाजितात्मनः विष्टं हयन्तो लसकं च्यावयन्तो विसूचिकाम् विष्टं हयन्तो लसकं च्यावयन्तो विसूचिकाम् अधरोत्तरमार्गाभ्यां सहसैवाजितात्मनः अधरोत्तरमार्गाभ्यां सहसैवाजितात्मनः विष्टं हयन्तो लसकं च्यावयन्तो विसूचिकाम् अधरोत्तरमार्गाभ्यां सहसैवाजितात्मनः विष्टं हयन्तो लसकं च्यावयन्तो विसूचिकाम् अधरोत्तरमार्गाभ्यां सहसैवाजितात्मनः प्रयातिनोर्ध्वं नाधस्तात् प्रयातिनोर्ध्वं नाधस्तात् आहारो न च पच्यते आहारो न च पच्यते आमाशये लसीभूतः आमाशये लसीभूतः तेन सोलसकस्मृतः तेन सोलसकस्मृतः प्रयातिनोर्ध्वं नाधस्तादाहारो न च पच्यते प्रयातिनोर्ध्वं नाधस्तादाहारो न च पच्यते आमाशये लसीभूतस्तेन सोलसकस्मृतः आमाशये लसीभूतस्तेन सोलसकस्मृतः प्रयातिनोर्ध्वं नाधस्तादाहारो न च पच्यते आमाशये लसीभूतस्तेन सोलसकस्मृतः प्रयातिनोर्ध्वं नाधस्तादाहारो न च पच्यते आमाशये लसीभूतस्तेन सोलसकस्मृतः विविधैर्वेदनोद्भेदैः वाय्वादिभृशकोपतः वाय्वादिभृशकोपतः सूचीभिरिव गात्राणि सूचीभिरिव गात्राणि विध्यतीति विसूचिका विध्यतीति विसूचिका विविधैर्वेदनोद्भेदैर्वाय्वादिभृशकोपतः विविधैर्वेदनोद्भेदैर्वाय्वादिभृशकोपतः सूचीभिरिव गात्राणि विध्यतीति विसूचिकात् सूचीभिरिव गात्राणि विध्यतीति विसूचिकात् विविधैर्वेदनोद्भेदैर्वाय्वादिभृशकोपतः सूचीभिरिव गात्राणि विध्यतीति विसूचिकात् विविधैर्वेदनोद्भेदैर्वाय्वादिभृशकोपतः सूचीभिरिव गात्राणि विध्यतीति विसूचिकात् तत्र शूलभ्रमाणाः कम्पस्तम्भादयोनिलात् पित्ताज्वरातिसारान्तः दाहतृट्प्रलयादयः तत्र शूलभ्रमाणाः कम्पस्तम्भादयोनिलात् पित्ताज्वरातिसारान्तर्दाहतृट्प्रलयादयः तत्र शूलभ्रमाणाः कम्पस्तम्भादयोनिलात् पित्ताज्वरातिसारान्तर्दाहतृट्प्रलयादयः तत्र शूलभ्रमाणाः कम्पस्तम्भादयोनिलात् पित्ताज्वरातिसारान्तर्दाहतृट्प्रलयादयः कफाच्छर्द्यङ्गगुरुता वाक्सङ्गष्ठीवनादयः कफाच्छर्द्यङ्गगुरुता वाक्सङ्गष्ठीवनादयः विशेषात् दुर्बलस्याल्प वह्नेर्वेगविधारिणः पीडितं मारुतेनान्नं श्लेष्मणारुद्धमन्तरा विशेषात् दुर्बलस्याल्पवह्नेर्वेगविधारिणः पीडितं मारुतेनान्नं श्लेष्मणारुद्धमन्तरा विशेषात् दुर्बलस्याल्पवह्नेर्वेगविधारिणः पीडितं मारुतेनान्नं श्लेष्मणारुद्धमन्तरा
विशेषाद्दुर्बलस्याल्पवह्नेर्वेगविधारिणः पीडितं मारुतेनान्नं श्लेष्मणा रुद्धमन्तरात् अलसंक्षोभितं दोषैः शल्यत्वेनैव संस्थितम् शूलादीन् कुरुते तीव्रान् छर्द्यति सारवर्जितान् अलसंक्षोभितं दोषैः शल्यत्वेनैव संस्थितम् शूलादीन् कुरुते तीव्रांश्छर्द्यति सारवर्जितान् अलसंक्षोभितं दोषैः शल्यत्वेनैव संस्थितम् शूलादीन् कुरुते तीव्रांश्छर्द्यति सारवर्जितान् अलसंक्षोभितं दोषैः शल्यत्वेनैव संस्थितम् शूलादीन् कुरुते तीव्रांश्छर्द्यति सारवर्जितान् सोलसोऽत्यर्थदुष्टास्तु दोषादुष्टामबद्धकाः यान्तस्तिर्यक्तनुं सर्वां दण्डवत्स्तम्भयन्ति चेत् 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 दण्डकालसकं नाम तं त्यजेदाशुकारिणम् दण्डकालसकं नाम तं त्यजेदाशुकारिणम् विरुद्धाध्यशनाजीर्ण शीलिनो विषलक्षणम् आमदोषं महाघोरं वर्जयेद्विषसंज्ञकम् विरुद्धाध्यशनाजीर्णशीलिनो विषलक्षणम् आमदोषं महाघोरं वर्जयेद्विषसंज्ञकम् विरुद्धाध्यशनाजीर्णशीलिनो विषलक्षणम् आमदोषं महाघोरं वर्जयेद्विषसंज्ञकम् विरुद्धाध्यशनाजीर्णशीलिनो विषलक्षणम् आमदोषं महाघोरं वर्जयेद्विषसंज्ञकम् विषरूपाशुकारित्वात् विरुद्धोपक्रमत्वतः विषरूपाशुकारित्वाद्विरुद्धोपक्रमत्वतः अथाममलसीभूतं साध्यं त्वरितमुल्लिखेत् पीत्वा सोग्रापटुफलं वार्युष्णं योजयेत्ततः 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 स्वेदनं
स्वेदनं फलवर्तिं च मलवातानुलोमनीं मलवातानुलोमनीं नाम्यमानानि चाङ्गानि भृशं स्विन्नानि वेष्टयेत् स्वेदनं फलवर्तिं च मलवातानुलोमनीं नाम्यमानानि चाङ्गानि भृशं स्विन्नानि वेष्टयेत् स्वेदनं फलवर्तिं च मलवातानुलोमनीं नाम्यमानानि चाङ्गानि भृशं स्विन्नानि वेष्टयेत् स्वेदनं फलवर्तिं च मलवातानुलोमनीं नाम्यमानानि चाङ्गानि भृशं स्विन्नानि वेष्टयेत् विसूच्यामतिवृद्धायां पार्ष्ण्योर्दाहः प्रशस्यते तदहश्चोपवास्यैनं विरिक्तवदुपाचरेत् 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 तीव्रार्तिरपि नाजीर्णी पिबेच्छूलघ्नमौषधम् आमसन्नो न लोनालं पक्तुं दोषौषधाशनम् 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 निहन्यादपि चैतेषां विभ्रमः सहसातुरम् निहन्यादपि चैतेषां विभ्रमः सहसातुरम् जीर्णाशने तु भैषज्यं युञ्ज्यात्स्तब्धगुरूदरे दोषशेषस्य पाकार्थम् अग्नेः सन्धुक्षणाय च जीर्णाशने तु भैषज्यं युञ्ज्यात्स्तब्धगुरूदरे दोषशेषस्य पाकार्थमग्नेः सन्धुक्षणाय च जीर्णाशने तु भैषज्यं युञ्ज्यात्स्तब्धगुरूदरे दोषशेषस्य पाकार्थमग्नेः सन्धुक्षणाय च जीर्णाशने तु भैषज्यं युञ्ज्यात्स्तब्धगुरूदरे दोषशेषस्य पाकार्थमग्नेः सन्धुक्षणाय च शान्तिरामविकाराणां भवति त्वपतर्पणात् त्रिविधं त्रिविधे दोषे तत्समीक्ष्य प्रयोजयेत् शान्तिरामविकाराणां भवति त्वपतर्पणात् त्रिविधं त्रिविधे दोषे तत्समीक्ष्य प्रयोजयेत्
शान्तिरामविकाराणां भवति त्वपतर्पणात् त्रिविधं त्रिविधे दोषे तत्समीक्ष्य प्रयोजयेत् शान्तिरामविकाराणां भवति त्वपतर्पणात् त्रिविधं त्रिविधे दोषे तत्समीक्ष्य प्रयोजयेत् तत्राल्पे लङ्घनं पथ्यं मध्ये लङ्घनपाचनं प्रभूते शोधनं तद्धि मूलादुन्मूलयेन्मलान् तत्राल्पे लङ्घनं पथ्यं मध्ये लङ्घनपाचनं प्रभूते शोधनं तद्धि मूलादुन्मूलयेन्मलान् तत्राल्पे लङ्घनं पथ्यं मध्ये लङ्घनपाचनं प्रभूते शोधनं तद्धि मूलादुन्मूलयेन्मलान् तत्राल्पे लङ्घनं पथ्यं मध्ये लङ्घनपाचनं प्रभूते शोधनं तद्धि मूलादुन्मूलयेन्मलान् एवमन्यानपि व्याधीन् स्वनिदानविपर्ययात् चिकित्सेदनुबन्धेतु सति हेतुविपर्ययम् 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 त्यक्त्वा यथा यथं वैद्यः युञ्ज्याद्व्याधिविपर्ययम् त्यक्त्वा यथा यथं वैद्यो युञ्ज्याद्व्याधिविपर्ययम् तदर्थकारि वा पक्वे दोषे वृद्धे च पावके हितमभ्यञ्जनस्नेह पानवस्त्यादियुक्तितः तदर्थकारि वा पक्वे दोषे वृद्धे च पावके हितमभ्यञ्जनस्नेह पानवस्त्यादियुक्तितः तदर्थकारि वा पक्वे दोषे वृद्धे च पावके हितमभ्यञ्जनस्नेह पानवस्त्यादियुक्तितः तदर्थकारि वा पक्वे दोषे वृद्धे च पावके हितमभ्यञ्जनस्नेह पानवस्त्यादियुक्तितः अजीर्णं च कफादामं तत्र शोफोक्षिगण्डयोः सद्यो भुक्त इवोद्गारः रसेकोत्क्लेशगौरवम् अजीर्णं च कफादामं तत्र शोफोक्षिगण्डयोः सद्यो भुक्त इवोद्गारः रसेकोत्क्लेशगौरवम् अजीर्णं च कफादामं तत्र शोफोक्षिगण्डयोः सद्यो भुक्त इवोद्गारः रसेकोत्क्लेशगौरवम् अजीर्णं च कफादामं तत्र शोफोक्षिगण्डयोः सद्यो भुक्त इवोद्गारः रसेकोत्क्लेशगौरवम्
विष्टब्धमनिलाच्छूल विबन्धाध्मानसादकृत पित्ताद्विदग्धं तृण्मोह भ्रमाम्लोद्गारदाहवत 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 लङ्घनं कार्यमामेतु विष्टब्धे स्वेदनं भृशम् विदग्धे वमनं यद्वा यथावस्थं हितं भवेत् लङ्घनं कार्यमामेतु विष्टब्धे स्वेदनं भृशम् विदग्धे वमनं यद्वा यथावस्थं हितं भवेत् लङ्घनं कार्यमामेतु विष्टब्धे स्वेदनं भृशम् विदग्धे वमनं यद्वा यथावस्थं हितं भवेत् लङ्घनं कार्यमामेतु विष्टब्धे स्वेदनं भृशम् विदग्धे वमनं यद्वा यथावस्थं हितं भवेत् गरीयसो भवेल्लीनात् आमादेव विलम्बिका कफवातानुबद्धाम लिङ्गातत्समसाधना गरीयसो भवेल्लीनादामादेव विलम्बिका कफवातानुबद्धाम लिङ्गातत्समसाधना गरीयसो भवेल्लीनादामादेव विलम्बिका कफवातानुबद्धाम लिङ्गातत्समसाधना गरीयसो भवेल्लीनादामादेव विलम्बिका कफवातानुबद्धाम लिङ्गातत्समसाधना अश्रद्धा हृद्यथा शुद्धे अप्युद्गारे रसशेषतः शयीत किञ्चिदेवात्र सर्वश्चानाशितो दिवा अश्रद्धा हृद्यथा शुद्धेऽप्युद्गारे रसशेषतः शयीत किञ्चिदेवात्र सर्वश्चानाशितो दिवा अश्रद्धा हृद्यथा शुद्धेऽप्युद्गारे रसशेषतः शयीत किञ्चिदेवात्र सर्वश्चानाशितो दिवा अश्रद्धा हृद्यथा शुद्धेऽप्युद्गारे रसशेषतः शयीत किञ्चिदेवात्र सर्वश्चानाशितो दिवा स्वप्यादजीर्णी सञ्जात बुभुक्षोद्यान्वितं लघु स्वप्यादजीर्णी सञ्जात बुभुक्षोद्यान्वितं लघु विबन्धोति प्रवृत्तिर्वा ग्लानिर्मारुतमूढता अजीर्णलिङ्गं सामान्यं विष्टम्भो गौरवं भ्रमः विबन्धोति प्रवृत्तिर्वा ग्लानिर्मारुतमूढता
विबन्धोऽतिप्रवृत्तिर्वा ग्लानिर्मारुतमूढता अजीर्णलिङ्गं सामान्यं विष्टं भोगौरवं भ्रमः अजीर्णलिङ्गं सामान्यं विष्टं भोगौरवं भ्रमः विबन्धोऽतिप्रवृत्तिर्वा ग्लानिर्मारुतमूढता अजीर्णलिङ्गं सामान्यं विष्टं भोगौरवं भ्रमः विबन्धोऽतिप्रवृत्तिर्वा ग्लानिर्मारुतमूढता अजीर्णलिङ्गं सामान्यं विष्टं भोगौरवं भ्रमः न चातिमात्रमेवान्नं न चातिमात्रमेवान्नम् आमदोषाय केवलम् आमदोषाय केवलम् द्विष्टविष्टं हि दग्धाम द्विष्टविष्टं हि दग्धाम गुरुरूक्षहिमाशुचि गुरुरूक्षहिमाशुचि न चातिमात्रमेवान्नमामदोषाय केवलम् न चातिमात्रमेवान्नमामदोषाय केवलम् द्विष्टविष्टं हि दग्धाम गुरुरूक्षहिमाशुचि द्विष्टविष्टं हि दग्धाम गुरुरूक्षहिमाशुचि न चातिमात्रमेवान्नमामदोषाय केवलम् द्विष्टविष्टं हि दग्धाम गुरुरूक्षहिमाशुचि न चातिमात्रमेवान्नमामदोषाय केवलम् द्विष्टविष्टं हि दग्धाम गुरुरूक्षहिमाशुचि विदाहि शुष्कमत्यम्बु विदाहि शुष्कमत्यम्बु लुतं चान्नं न जीर्यति लुतं चान्नं न जीर्यति उपतप्तेन भुक्तं च उपतप्तेन भुक्तं च शोकक्रोधक्षुदादिभिः शोकक्रोधक्षुदादिभिः विदाहि शुष्कमत्यम्बु प्लुतं चान्नं न जीर्यति विदाहि शुष्कमत्यम्बु प्लुतं चान्नं न जीर्यति उपतप्तेन भुक्तं च शोकक्रोधक्षुदादिभिः उपतप्तेन भुक्तं च शोकक्रोधक्षुदादिभिः विदाहि शुष्कमत्यम्बु प्लुतं चान्नं न जीर्यति उपतप्तेन भुक्तं च शोकक्रोधक्षुदादिभिः विदाहि शुष्कमत्यम्बु प्लुतं चान्नं न जीर्यति उपतप्तेन भुक्तं च शोकक्रोधक्षुदादिभिः मिश्रं पथ्यमपथ्यं च मिश्रं पथ्यमपथ्यं च भुक्तं समशनं मतम् भुक्तं समशनं मतम् विद्यादध्यशनं भूयः विद्यादध्यशनं भूयः भुक्तस्योपरि भोजनम् भुक्तस्योपरि भोजनम् मिश्रं पथ्यमपथ्यं च भुक्तं समशनं मतम् मिश्रं पथ्यमपथ्यं च भुक्तं समशनं मतम् विद्यादध्यशनं भूयो भुक्तस्योपरि भोजनम् विद्यादध्यशनं भूयो भुक्तस्योपरि भोजनम् मिश्रं पथ्यमपथ्यं च भुक्तं समशनं मतम् विद्यादध्यशनं भूयो भुक्तस्योपरि भोजनम् मिश्रं पथ्यमपथ्यं च भुक्तं समशनं मतम् विद्यादध्यशनं भूयो भुक्तस्योपरि भोजनम् अकाले बहुचाल्पं वा अकाले बहुचाल्पं वा भुक्तं तु विषमाशनम् भुक्तं तु विषमाशनम् त्रीण्यप्येतानि मृत्युं वा त्रीण्यप्येतानि मृत्युं वा घोरान् व्याधीन् सृजन्ति वा घोरान् व्याधीन् सृजन्ति वा अकाले बहुचाल्पं वा भुक्तं तु विषमाशनम् अकाले बहुचाल्पं वा भुक्तं तु विषमाशनम् त्रीण्यप्येतानि मृत्युं वा घोरान् व्याधीन् सृजन्ति वा त्रीण्यप्येतानि मृत्युं वा घोरान् व्याधीन् सृजन्ति वा अकाले बहुचाल्पं वा भुक्तं तु विषमाशनम् त्रीण्यप्येतानि मृत्युं वा घोरान् व्याधीन् सृजन्ति वा अकाले बहुचाल्पं वा भुक्तं तु विषमाशनम् त्रीण्यप्येतानि मृत्युं वा घोरान् व्याधीन् सृजन्ति वा काले सात्म्यं शुचिहितं काले सात्म्यं शुचिहितं स्निग्धोष्णं लघुतन्मनाः स्निग्धोष्णं लघुतन्मनाः षड्रसं मधुरप्रायं षड्रसं मधुरप्रायं नातिद्रुतविलम्बितं
नातिद्रुतविलम्बितम् काले सात्म्यं शुचिहितं स्निग्धोष्णं लघुतन्मनाः काले सात्म्यं शुचिहितं स्निग्धोष्णं लघुतन्मनाः षड्रसं मधुरप्रायं नातिद्रुतविलम्बितम् षड्रसं मधुरप्रायं नातिद्रुतविलम्बितम् काले सात्म्यं शुचिहितं स्निग्धोष्णं लघुतन्मनाः षड्रसं मधुरप्रायं नातिद्रुतविलम्बितम् काले सात्म्यं शुचिहितं स्निग्धोष्णं लघुतन्मनाः षड्रसं मधुरप्रायं नातिद्रुतविलम्बितम् स्नातः क्षुद्वान् विविक्तस्थः स्नातः क्षुद्वान् विविक्तस्थः धौतपादकराननः धौतपादकराननः तर्पयित्वा पितॄन् देवान् तर्पयित्वा पितॄन् देवान् अतिथीन् बालकान् गुरून् अतिथीन् बालकान् गुरून् स्नातः क्षुद्वान् विविक्तस्थो धौतपादकराननः स्नातः क्षुद्वान् विविक्तस्थो धौतपादकराननः तर्पयित्वा पितॄन् देवान् अतिथीन् बालकान् गुरून् तर्पयित्वा पितॄन् देवान् अतिथीन् बालकान् गुरून् स्नातः क्षुद्वान् विविक्तस्थो धौतपादकराननः तर्पयित्वा पितॄन् देवान् अतिथीन् बालकान् गुरून् स्नातः क्षुद्वान् विविक्तस्थो धौतपादकराननः तर्पयित्वा पितॄन् देवान् अतिथीन् बालकान् गुरून् प्रत्यवेक्ष्यतिरश्चोऽपि प्रतिपन्नपरिग्रहान् समीक्ष्य सम्यगात्मानम् अनिन्दन्नब्रुवन्द्रवम् प्रत्यवेक्ष्यतिरश्चोऽपि प्रतिपन्नपरिग्रहान् समीक्ष्य सम्यगात्मानमनिन्दन्नब्रुवन्द्रवम् प्रत्यवेक्ष्यतिरश्चोऽपि प्रतिपन्नपरिग्रहान् समीक्ष्य सम्यगात्मानमनिन्दन्नब्रुवन्द्रवम् प्रत्यवेक्ष्यतिरश्चोऽपि प्रतिपन्नपरिग्रहान् समीक्ष्य सम्यगात्मानमनिन्दन्नब्रुवन्द्रवम् इष्टमिष्टैः सहाश्नीयात् शुचिभक्तजनाहृतम् इष्टमिष्टैः सहाश्नीयात् शुचिभक्तजनाहृतम् भोजनं तृणकेशादि जुष्टमुष्णीकृतं पुनः शाकावरान्न भूयिष्ठम् अत्युष्णलवणं त्यजेत् भोजनं तृणकेशादि जुष्टमुष्णीकृतं पुनः शाकावरान्न भूयिष्ठमत्युष्णलवणं त्यजेत् भोजनं तृणकेशादि जुष्टमुष्णीकृतं पुनः शाकावरान्न भूयिष्ठमत्युष्णलवणं त्यजेत् भोजनं तृणकेशादि जुष्टमुष्णीकृतं पुनः शाकावरान्न भूयिष्ठमत्युष्णलवणं त्यजेत् किलाटदधिकूचीका क्षारशुक्ताममूलकम् कृशशुष्कवराहावि गोमत्स्यमहिषामिषम् किलाटदधिकूचीका क्षारशुक्ताममूलकम् कृशशुष्कवराहावि गोमत्स्यमहिषामिषम् किलाटदधिकूचीका क्षारशुक्ताममूलकम् कृशशुष्कवराहावि गोमत्स्यमहिषामिषम्
किलाटदधिकूचीकाक्षारशुक्ताममूलकम् कृशशुष्कवराहाविगोमत्स्यमहिषामिषम् माषनिष्पावशालूक विसपिष्टविरूढकम् शुष्कशाकानि हाणितं च न शीलयेत् माषनिष्पावशालूक विसपिष्टविरूढकम् शुष्कशाकानि यवकान् हाणितं च न शीलयेत् माषनिष्पावशालूक विसपिष्टविरूढकम् शुष्कशाकानि यवकान् हाणितं च न शीलयेत् माषनिष्पावशालूक विसपिष्टविरूढकम् शुष्कशाकानि यवकान् हाणितं च न शीलयेत् शीलयेच्छालिगोधूम यवषष्टिकजाङ्गलम् सुनिषण्णकजीवन्ती बालमूलकवास्तुकम् शीलयेच्छालिगोधूम यवषष्टिकजाङ्गलम् सुनिषण्णकजीवन्ती बालमूलकवास्तुकम् शीलयेच्छालिगोधूम यवषष्टिकजाङ्गलम् सुनिषण्णकजीवन्ती बालमूलकवास्तुकम् शीलयेच्छालिगोधूम यवषष्टिकजाङ्गलम् सुनिषण्णकजीवन्ती बालमूलकवास्तुकम् पथ्यामलकमृद्वीका पटोलीमुद्गशर्कराः घृतदिव्योदकक्षीर क्षौद्रदाडिमसैन्धवम् पथ्यामलकमृद्वीका पटोलीमुद्गशर्कराः घृतदिव्योदकक्षीरक्षौद्रदाडिमसैन्धवम् पथ्यामलकमृद्वीका पटोलीमुद्गशर्कराः घृतदिव्योदकक्षीरक्षौद्रदाडिमसैन्धवम् पथ्यामलकमृद्वीका पटोलीमुद्गशर्कराः घृतदिव्योदकक्षीरक्षौद्रदाडिमसैन्धवम् त्रिफलां मधुसर्पिर्भ्याम् निशिनेत्रबलाय च स्वास्थ्यानुवृत्तिकृद्यच्च रोगोच्छेदकरं च यत् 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 विसेक्षुमोच चोचाम्र मोदकोत्कारिकादिकम् अद्याद्रव्यं गुरुस्निग्धम् स्वादुमन्दं स्थिरं पुरः विसेक्षुमोच चोचाम्र मोदकोत्कारिकादिकम् अद्याद्रव्यं गुरुस्निग्धं स्वादुमन्दं स्थिरं पुरः
विसेक्षुमोच चोचाम्रमोदकोत्कारिकादिकम् अद्याद्रव्यं गुरुस्निग्धं स्वादुमन्दं स्थिरं पुरः विसेक्षुमोच चोचाम्रमोदकोत्कारिकादिकम् अद्याद्रव्यं गुरुस्निग्धं स्वादुमन्दं स्थिरं पुरः विपरीतमतश्चान्ते विपरीतमतश्चान्ते मध्यें ललवणोत्कटम् मध्यें ललवणोत्कटम् विपरीतमतश्चान्ते मध्यें ललवणोत्कटम् विपरीतमतश्चान्ते मध्यें ललवणोत्कटम् अन्नेन कुक्षेर्द्वावंशौ अन्नेन कुक्षेर्द्वावंशौ पानेनैकं प्रपूरयेत् पानेनैकं प्रपूरयेत् आश्रयं पवनादीनाम् आश्रयं पवनादीनां चतुर्थमवशेषयेत् चतुर्थमवशेषयेत् अन्नेन कुक्षेर्द्वावंशौ पानेनैकं प्रपूरयेत् अन्नेन कुक्षेर्द्वावंशौ पानेनैकं प्रपूरयेत् आश्रयं पवनादीनां चतुर्थमवशेषयेत् आश्रयं पवनादीनां चतुर्थमवशेषयेत् अन्नेन कुक्षेर्द्वावंशौ पानेनैकं प्रपूरयेत् आश्रयं पवनादीनां चतुर्थमवशेषयेत् अन्नेन कुक्षेर्द्वावंशौ पानेनैकं प्रपूरयेत् आश्रयं पवनादीनां चतुर्थमवशेषयेत् अनुपानं हिमं वारि अनुपानं हिमं वारि यवगोधूमयोर्हितं यवगोधूमयोर्हितं दध्नि मध्ये विषेक्षौद्रे दध्नि मध्ये विषेक्षौद्रे कोष्णं पिष्टमयेषु तु कोष्णं पिष्टमयेषु तु अनुपानं हिमं वारि यवगोधूमयोर्हितं अनुपानं हिमं वारि यवगोधूमयोर्हितं दध्नि मध्ये विषेक्षौद्रे कोष्णं पिष्टमयेषु तु दध्नि मध्ये विषेक्षौद्रे कोष्णं पिष्टमयेषु तु अनुपानं हिमं वारि यवगोधूमयोर्हितं दध्नि मध्ये विषेक्षौद्रे कोष्णं पिष्टमयेषु तु अनुपानं हिमं वारि यवगोधूमयोर्हितं दध्नि मध्ये विषेक्षौद्रे कोष्णं पिष्टमयेषु तु शाकमुद्गादिविकृतौ शाकमुद्गादिविकृतौ मस्तु तक्राम्लकाञ्जिकम् मस्तु तक्राम्लकाञ्जिकम् सुराकृशानां पुष्ट्यर्थं सुराकृशानां पुष्ट्यर्थं स्थूलानां तु मधूदकम् स्थूलानां तु मधूदकम् शाकमुद्गादिविकृतौ मस्तु तक्राम्लकाञ्जिकम् शाकमुद्गादिविकृतौ मस्तु तक्राम्लकाञ्जिकम् सुराकृशानां पुष्ट्यर्थं स्थूलानां तु मधूदकम् सुराकृशानां पुष्ट्यर्थं स्थूलानां तु मधूदकम् शाकमुद्गादिविकृतौ मस्तु तक्राम्लकाञ्जिकम् सुराकृशानां पुष्ट्यर्थं स्थूलानां तु मधूदकम् शाकमुद्गादिविकृतौ मस्तु तक्राम्लकाञ्जिकम् सुराकृशानां पुष्ट्यर्थं स्थूलानां तु मधूदकम् शोषे मांसरसो मद्यं शोषे मांसरसो मद्यं मांसे स्वल्पे च पावके मांसे स्वल्पे च पावके व्याध्यौषधाध्वभाष्यस्त्री व्याध्यौषधाध्वभाष्यस्त्री लङ्घनातपकर्मभिः लङ्घनातपकर्मभिः शोषे मांसरसो मद्यं मांसे स्वल्पे च पावके शोषे मांसरसो मद्यं मांसे स्वल्पे च पावके व्याध्यौषधाध्वभाष्यस्त्री लङ्घनातपकर्मभिः व्याध्यौषधाध्वभाष्यस्त्री लङ्घनातपकर्मभिः शोषे मांसरसो मद्यं मांसे स्वल्पे च पावके व्याध्यौषधाध्वभाष्यस्त्री लङ्घनातपकर्मभिः शोषे मांसरसो मद्यं मांसे स्वल्पे च पावके व्याध्यौषधाध्वभाष्यस्त्री लङ्घनातपकर्मभिः क्षीणे वृद्धे च बाले च
क्षीणे वृद्धे च बाले च पयः पथ्यं यथामृतम् पयः पथ्यं यथामृतम् क्षीणे वृद्धे च बाले च पयः पथ्यं यथामृतम् क्षीणे वृद्धे च बाले च पयः पथ्यं यथामृतम् विपरीतं यदन्नस्य विपरीतं यदन्नस्य गुणैः स्यादविरोधि च गुणैः स्यादविरोधि च अनुपानं समासेन अनुपानं समासेन सर्वदा तत्प्रशस्यते सर्वदा तत्प्रशस्यते विपरीतं यदन्नस्य गुणैः स्यादविरोधि च विपरीतं यदन्नस्य गुणैः स्यादविरोधि च अनुपानं समासेन सर्वदा तत्प्रशस्यते अनुपानं समासेन सर्वदा तत्प्रशस्यते विपरीतं यदन्नस्य गुणैः स्यादविरोधि च अनुपानं समासेन सर्वदा तत्प्रशस्यते विपरीतं यदन्नस्य गुणैः स्यादविरोधि च अनुपानं समासेन सर्वदा तत्प्रशस्यते अनुपानं करोत्यूर्जाम् अनुपानं करोत्यूर्जाम् तृप्तिं व्याप्तिं दृढाङ्गताम् तृप्तिं व्याप्तिं दृढाङ्गताम् अन्नसङ्घातशैथिल्य अन्नसङ्घातशैथिल्य विक्लित्तिजरणानि च विक्लित्तिजरणानि च अनुपानं करोत्यूर्जां तृप्तिं व्याप्तिं दृढाङ्गताम् अनुपानं करोत्यूर्जां तृप्तिं व्याप्तिं दृढाङ्गताम् अन्नसङ्घातशैथिल्य विक्लित्तिजरणानि च अन्नसङ्घातशैथिल्य विक्लित्तिजरणानि च अनुपानं करोत्यूर्जां तृप्तिं व्याप्तिं दृढाङ्गताम् अन्नसङ्घातशैथिल्य विक्लित्तिजरणानि च अनुपानं करोत्यूर्जां तृप्तिं व्याप्तिं दृढाङ्गताम् अन्नसङ्घातशैथिल्य विक्लित्तिजरणानि च नूर्ध्वजतृगदश्वास नोर्ध्वजतृगदश्वास कासोरहक्षतपीनसे कासोरहक्षतपीनसे गीतभाष्यप्रसङ्गे च गीतभाष्यप्रसङ्गे च स्वरभेदे च तद्धितम् स्वरभेदे च तद्धितम् नूर्ध्वजतृगदश्वास कासोरहक्षतपीनसे नोर्ध्वजतृगदश्वास कासोरहक्षतपीनसे गीतभाष्यप्रसङ्गे च स्वरभेदे च तद्धितम् गीतभाष्यप्रसङ्गे च स्वरभेदे च तद्धितम् नूर्ध्वजतृगदश्वास कासोरहक्षतपीनसे गीतभाष्यप्रसङ्गे च स्वरभेदे च तद्धितम् नोर्ध्वजतृगदश्वास कासोरहक्षतपीनसे गीतभाष्यप्रसङ्गे च स्वरभेदे च तद्धितम् प्रक्लिन्नदेहमेहाक्षि प्रक्लिन्नदेहमेहाक्षि गलरोगव्रणातुराः गलरोगव्रणातुराः पानं त्यजेयुः सर्वश्च पानं त्यजेयुः सर्वश्च भाष्याद्वशयनं त्यजेत् भाष्याद्वशयनं त्यजेत् प्रक्लिन्नदेहमेहाक्षि गलरोगव्रणातुराः प्रक्लिन्नदेहमेहाक्षि गलरोगव्रणातुराः पानं त्यजेयुः सर्वश्च भाष्याद्वशयनं त्यजेत् पानं त्यजेयुः सर्वश्च भाष्याद्वशयनं त्यजेत् प्रक्लिन्नदेहमेहाक्षि गलरोगव्रणातुराः पानं त्यजेयुः सर्वश्च भाष्याद्वशयनं त्यजेत् प्रक्लिन्नदेहमेहाक्षि गलरोगव्रणातुराः पानं त्यजेयुः सर्वश्च भाष्याद्वशयनं त्यजेत् पीत्वा भुक्त्वा तपं वह्निं पीत्वा भुक्त्वा तपं वह्निं यानं प्लवनवाहनं यानं प्लवनवाहनं पीत्वा भुक्त्वा तपं वह्निं यानं प्लवनवाहनं पीत्वा भुक्त्वा तपं वह्निं यानं प्लवनवाहनम् प्रसृष्टे विण्मूत्रे हृदि सुविमले दोषे स्वपथगे प्रसृष्टे विण्मूत्रे हृदि सुविमले दोषे स्वपथगे विशुद्धे चोद्गारे क्षुदुपगमने वातेऽनुसरति
विशुद्धे चोद्गारे क्षुदुपगमने वातेऽनुसरति तथाज्ञावुद्रिक्ते विशतकरणे देहे च सुलभौ तथाज्ञावुद्रिक्ते विशदकरणे देहे च सुलभौ प्रयुञ्जीताहारं विधिनियमितं कालस्य हि मतः प्रयुञ्जीताहारं विधिनियमितं कालस्य हि मतः प्रसृष्टे विण्मूत्रे हृदि सुविमले दोषे स्वपथगे विशुद्धे चोद्गारे क्षुदुपगमने वातेऽनुसरति प्रसृष्टे विण्मूत्रे हृदि सुविमले दोषे स्वपथगे विशुद्धे चोद्गारे क्षुदुपगमने वातेऽनुसरति तथाज्ञावुद्रिक्ते विशदकरणे देहे च सुलभौ प्रयुञ्जीताहारं विधिनियमितं कालस्य हि मतः तथाज्ञावुद्रिक्ते विशदकरणे देहे च सुलभौ प्रयुञ्जीताहारं विधिनियमितं कालस्य हि मतः प्रसृष्टे विण्मूत्रे हृदि सुविमले दोषे स्वपथगे विशुद्धे चोद्गारे क्षुदुपगमने वातेऽनुसरति तथाज्ञावुद्रिक्ते विशदकरणे देहे च सुलभौ प्रयुञ्जीताहारं विधिनियमितं कालस्य हि मतः प्रसृष्टे विण्मूत्रे हृदि सुविमले दोषे स्वपथगे विशुद्धे चोद्गारे क्षुदुपगमने वातेऽनुसरति तथाज्ञावुद्रिक्ते विशदकरणे देहे च सुलभौ प्रयुञ्जीताहारं विधिनियमितं कालस्य हि मतः इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने मात्राशितीयो नाम अष्टमोऽध्यायः।